ध्येयं सदा परिभवग्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं धृत्यार्तिहं प्रणतपालभवाब्धिपूतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। वेदस्तुतेः प्रथमः श्लोकः वर्तते जय जय जह्यजाम् इति। अस्मिन् श्लोके यानि पदानि सन्ति पदानां ये अर्थाः सन्ति तद्विषये गतदिने सामान्येन विचारः कृतः। अद्य वाक्यार्थः कः वर्तते इति वाक्यार्थः प्रदर्श्यते। यद्यपि अस्य पद्यस्य विविधानि व्याख्यानानि सन्ति तथापि श्रीधरस्वामिनः भावार्थदीपिकामेव व्याख्याम् अनुसृत्य अत्र किञ्चित् उच्यते। अस्मिन् पद्ये अनेकानि वाक्यानि सन्ति। तत्र प्रथमं वाक्यं वर्तते जय जय। मध्यमपुरुषस्य क्रिया वर्तते, तस्मात् त्वम् इति कर्तृपदं बोध्यम्। श्रुतयः भगवन्तं वदन्ति, हे भगवन् त्वं जय जय। जय उत्कर्षम् आविष्कुरु। स्वकीयः उत्कर्षः भवता त्वया आविष्करणीयः। जय जय इति द्वित्वं नित्यवीप्सयोः इति सूत्रेण वर्तते। वीप्सायां द्वित्वम्। अत्र वीप्सया भगवती श्रुतीनाम् आदरातिशयः द्योत्यते। एवं द्वित्वेन अत्र श्रुतीनाम् आदरः व्यङ्ग्यः। अतः साहित्यशास्त्रदृष्ट्या वस्तुध्वनिः इति वक्तुं शक्यते। स्वामिना उक्तम् आदरे वीप्सा। हे भगवन् त्वं स्वकीयम् उत्कर्षं प्रदर्शय। तर्हि भगवान् प्रष्टुं शक्नोति श्रुतीः प्रति केन व्यापारेण अहं
स्वकीयम उत्कर्षम आविष्कुर्याम तदा श्रुतयः तम व्यापारम कथयन्ति द्वितीयेन वाक्येन। त्वं जय जय इति प्रथमं वाक्यं, द्वितीयं वाक्यं वर्तते जहि, त्वं जहि, त्वं विनाशय। हनन रूपेण व्यापारेण नाश रूपेण व्यापारेण स्वकीयम उत्कर्षम त्वं प्रकटय। एतादृशः शत्रुः यः केनापि न म्रियते न नाश्यते तदा तादृशः शत्रोः नाशं यः करोति तेन नाशेन तस्य उत्कर्षः सिद्धः भवति। यथा केनापि हन्तुम् अशक्यः रावणः भगवता रामेण हतः, अतः रावण हननेन भगवतः रामस्य उत्कर्षः आविष्कृतः प्रकटितः भवति। तथैव अत्र जहि विनाशय अनेन हनन रूपेण व्यापारेण भवतः उत्कर्षः अस्माकम् अपि गोचरः भविष्यति। अतः व्यापारः उच्यते केन व्यापारेण उत्कर्षम आविष्कुर्याम तर्हि अनेन वाक्येन प्रतिपाद्यते जहि हनन रूपेण व्यापारेण विनाश रूपेण व्यापारेण विनाश रूपेण व्यापारेण उत्कर्षम आविष्कुरु। त्वं जहि हनन क्रिया सकर्मिका वर्तते। कर्म बिना हननम न संभवति। तर्हि भगवान पृच्छति कस्य हननम कार्यम, हनन क्रियायाः कर्म किं वर्तते। तर्हि श्रुतयः कथयन्ति अजाम यहि जहि। अजा अजा शब्देन अत्र माया विवक्षिता। अजामेकां लोहित कृष्ण रूपाम इत्यादि श्रुतिषु अजापदेन माया प्रधानम प्रकृति ही स्वीकृता। तो अजाम मायाम जहि, मायाम अपसारय। तर्हि
भगवता पृच्छ्यते मामकीना एषा या वर्तते शक्तिः अजा सा किमर्थं हन्तव्या। अजा वर्तते सगुणा गुणमयी यतः सत्वरजस तमोमयी एषा विराजते। गुणवती या भवति सा तु परिपालनीया भवति, हन्तव्या कथं भवति। तर्हि कथं भवतीभिः प्रतिपाद्यते यत अजा मया हन्तव्या। कथं भवतीभिः अहं प्रेर्ये त्वं अजां जहि। तर्हि श्रुतयः कथयन्ति यद्यपि एषा गुणवती राजते तथापि अस्याः गुणाः दोषाय सन्ति। तो कीदृशीं अजां जहि। या अजा दोषगृहीत गुणा वर्तते। दोषाय गृहीताः गुणाः यया तां दोषगृहीत गुणां भगवान् पृच्छति। अत्र अजायाः ये गुणाः सन्ति ते कथं दोषाय भवन्ति। एषु गुणेषु दोषत्वं कथम् आगतम्। तर्हि अस्य अभिप्रायं टीकाकारः प्रतिपादयति यत् दोषाय आनंदादि आवरणाय गृहीता गुणाययाताम। ये जीवाः सन्ति ते वस्तुतः त्वदभिन्नाः, ते चिन्मयाः आनंदस्वरूपाः विराजन्ते। जीवानां चिन्मयत्वम् आनंदस्वरूपत्वं यः वर्तते, आनंदस्वरूपं यदस्ति तत् अनया अजया आच्छाद्यते। अजाजा वर्तते माया, तस्यां द्विविधा शक्ति वर्तते। एका वर्तते आवरण शक्ति, अपरा वर्तते विक्षेप शक्ति। ऐसा त्वदीया अजा यद अस्ति तत् आच्छादयति, यत नास्ति तत् दर्शयति। यथा तमः अंधकारः विद्यमानानपि वनिता मुखादिरूपान् रमणीयान् पदार्थान् आच्छादयति, आवृणोति।
तमोवत अस्याम अजायाम आवरकत्वं वर्तते, आवरण शक्ति वर्तते। अजावशादेव मायावशादेव जीवाः स्वकीयं वास्तवं चिदानंदमय स्वरूपं न विदन्ति। ईशा तदपि दर्शयति यत् वस्तुतः नास्ति एतत् समस्तं जगत् नाम रूपम च यत् वर्तते नाम रूपात्मकं जगत्। तो नाम रूपे वस्तुतः न स्तः, भेदः वस्तुतः नास्ति। त्वमेव सर्वत्र मायया स्वया शक्त्या भिन्नवत् आभासी। अतः ईसा अजा अवर्तमानानपि भेदान् दर्शयति। यथा आभासः यस्य नेत्रे रोगः भवति, मोतियाबिंद इति हिंदी भाषायां रोगः प्रसिद्धः। तेन रोगेण ग्रस्तं नेत्रं द्वौ चंद्रौ दर्शयति, बहून् चंद्रान् वा दर्शयति। चंद्रः एक एव वर्तते, द्वित्वं नास्ति, बहुत्वं नास्ति। पृथिव्याः चंद्रमसि अवर्तमानम् अपि पदार्थं दोषग्रस्तं नेत्रं दर्शयति। एवं सतः आवरकत्वं असतः प्रदर्शकत्वं च मायायां वर्तते। भवता एव ब्रह्मणे चतुश्लोक्यां मायायाः स्वरूपं प्रतिपादितं। ऋते अर्थं यत् प्रतीयेत न प्रतीयेत चात्मनि तद विद्यात् आत्मनो मायां यथा भासः यथा तमः। अतः अदसीयाः गुणाः दोषाय सन्ति। अतः एषा हन्तव्या वर्तते, विनाश्या वर्तते, अपसारणीया वर्तते। एषा तो दोषाय जीवस्वरूपावरणाय असत्पदार्थ प्रदर्शनाय च यया एते सत्वादयः गुणाः गृहीताः। अतः तां जहि यस्य गुणाः परपीडनाय भवन्ति स गुणवानपि
हन्तव्यः अपसारणीयः एव भवति। मणिना भूषितः अपि सर्पः किम अपसारणीयः हन्तव्यः न भवति। अतः दोषगृभीत गुणायायेषा अजा वर्तते ताम अजाम त्वं जहि। त्वं दोषगृभीत गुणाम अजाम जहि। अत्र श्रीधर स्वामिना अलंकारध्वनिः सूच्यते। यथा स्वैरिणी स्त्री भवति तस्याः सौंदर्यादयः गुणाः परप्रतारणाय भवन्ति। अतः या स्वैरिणी वर्तते परान् प्रतारयति वंचयति सज्जनान् दुःखा करोति सतः हन्ति स्व सौंदर्यजालेन बद्ध्वा। अतः एतादृशी या स्वैरिणी वर्तते यह सज्जनान् हन्ति पीडयति। अतः स्वैरिणी इव एषा अजा भवता हन्तव्या। एषा अजा स्त्री वर्तते अतः स्त्री न हन्तव्या इति त्वया संशयः न कर्तव्यः। भवता नानावताराः गृह्यन्ते गृहीष्यन्ते गृहीताश्च तत्र एतादृश्यः स्त्रियोऽपि घातिताः ताडका पूतना प्रभृतयः। अतः एनां दोषगृभीत गुणाम् अजाम जहि। इयं हि स्वैरिणीव परप्रतारणाय गुणान् गृह्णाति अतः हन्तव्या इति स्वामिनः वचनम्। तो अजा स्वैरिणी इव इति उपमालंकारध्वनिः काव्यशास्त्रदृशा अत्र ज्ञातुं शक्यते। पुनः अग्रे प्रश्नः उत्थाप्यते भगवता। वस्तुतः भगवत्पक्षतः प्रश्नाः उत्थाप्यन्ते स्वामिना कि यदि एषा स्वैरिणी वर्तते तर्हि सा एषा अजा मयि अपि दोषम् उद्भावयेत् मामपि दूषितं कुर्यात्। तर्हि अस्याः हनने मयि का शक्तिः वर्तते। अहम् एनां हन्तुम् असमर्थः। ईदृशी अजा या दूषणम् एव यस्याः प्रवृत्तिः अस्ति तो मयि अपि एषा दूषयेत्
तर्हि अहमेव भवतीभिः हननाय कथं प्रार्थ्ये तदा भगवतः अभिप्रायं वित्वा विज्ञाय श्रुतयः अग्रिमं तृतीयं वाक्यं वदन्ति। तृतीयं वाक्यं वर्तते यत् एषा अजा त्वदधीना वर्तते, त्वयि दोषाधाने अस्याः सामर्थ्यं नास्ति। तमः तेजः कथं दूषयिष्यति? भवान् समग्रैश्वर्यशाली। वाक्यं वर्तते यत् यस्मात् कारणात् त्वम् असि, त्वमेव विद्यसे। कीदृशः त्वं विद्यसे, कीदृशः त्वं वर्तसे? तर्हि कथयति समस्तभगः, समस्ताः भगाः समवरुद्ध समस्तभगः, सम्यक् अवरुद्धाः सम्यक् रूपेण प्राप्ताः समग्राः भगाः ऐश्वर्याणि येन सह त्वयि समग्रम ऐश्वर्यं समग्रम सामर्थ्यम अवरुद्धं वर्तते, संप्राप्तं वर्तते। त्वयि एव समग्रम सामर्थ्यम, अतः त्वमेव एतस्याः हनने शक्तः। तर्हि भगवान् पिपृच्छति, प्रष्टुम इच्छति, एतादृशं सौन्दर्यं केन मह्यं दत्तं, कुतः आगतं? तर्हि श्रुतयः वदन्ति न केनापि भगवती त्वयि ऐश्वर्यं समग्रं समायातं, न केनापि दत्तं, अपितु आत्मना एव स्वरूपेणैव त्वं स्वकीयेन स्वरूपेणैव समग्राणि ऐश्वर्याणि त्वयैव प्राप्तानि। समग्रैश्वर्यं भावत्कं स्वरूपं वर्तते। स्वरूपात् कश्चिदपि पदार्थः च्युतः रहितः भवितुं नार्हति। आत्मना एव समवरुद्ध समस्तभगः त्वम् असि। अतः समग्रैश्वर्यशालित्वात् एषा त्वदधीनैव वर्तते अजा। अजा सा एषा अजा त्वयि दोषं न धास्यति। यत् यस्मात् कारणात् त्वं समवरुद्ध भगः असि,
तस्मात् कारणात् एषा अजा त्वत्स्वरूप तिरोधाने समर्था नास्ति। अतः त्वमेव अस्याः हनने अपसारणे योग्यः। अनया पुंश्चल्या अजया नानाजीवाः प्रतारिताः प्रतार्यन्ते च। अतः जीवेषु या वर्तते अस्याः अजायाः प्रभावः असौ प्रभावः त्वया निःसारणीयः। तर्हि भगवान् पुनः प्रश्नं कुर्यात्, पृच्छेत्। जीवाः अपि मदरूपाः एव यदि सन्ति तस्स्वज्ञानवैराग्यादिना स्वयमेव अजायाः मायायाः यः प्रभावः वर्तते तं स्वयमेव निराकरिष्यन्ति। एतदर्थम् अहमेव कथं प्रार्थ्यते भवद्भिः। स्वामी लिखति, स्वयमेव ते ज्ञानवैराग्यादिना किं न हन्युः एताम् अजाम्, किं न मारयेयुः नाशयेयुः अपसारयेयुः। तर्हि कथयति, जीवेजा श्रुतयः वदन्ति एवं नास्ति। जीवेषु याः शक्तयः सन्ति, ज्ञानादयः याः शक्तयः सन्ति, तासां शक्तीनां भवानेव अवबोधकः असि। भवानेव शक्तीनां अवबोधकः विराजते। अतः संबुद्धिपदेन सूचयन्ति, हे अखिल शक्ति अवबोधक जीवानां याः अखिलाः ज्ञानवैराग्यादयः शक्तयः तासाम् अवबोधक। अत्र जीवपदस्य वाचकं पदं वर्तते अगजगदोकसाम्। त अजां जहि अस्मिन् वाक्ये अगजगदोकसाम् अजां जहि इत्यर्थः। तत्पदस्य अन्वयः अजया सह वर्तते, अर्थात स्थावर जंगमात्मकः यः जीवलोकः अगानि स्थावराणि जगन्ति एवं चरानि च ओकांसि शरीराणि येषां ते अग जगदोकसः जीवाः तेषाम् अगजगदोकसां जीवानाम् अजां त्वं जहि। एतत्पदस्य अन्वयः
अजया वर्तते इति पूर्वं विस्मृतम्। अत्र जीवाः ये सन्ति ते स्वयं स्वकीयम् अज्ञानं स्वकीयाम् अजाम् अपसारयितुं समर्थाः न सन्ति। अतः वाक्यम् एतत् वर्तते, हे अखिल शक्त्यवबोधक, जीवानां ज्ञान वैराग्यादीनां शक्तीनाम् अवबोधक, त्वम् असि, अवबोधकः असि। तर्हि पुनः प्रश्नः उत्थाप्यते, अहमेव जीवानां सकलशक्तीनाम् अवबोधकः अस्मि। अत्र प्रमाणं किम्? तर्हि श्रुतयः वदन्ति, वयमेव प्रमाणभूताः। निगमः यत्र प्रमाणभूतः, अर्थात वयमेव प्रमाणभूताः। तर्हि भगवान् पुनः पृच्छति, भवत्यः अथवा निगमः शब्दात्मकः वर्तते, तस्य शब्दात्मकस्य निगमस्य मयि मद्विषये एतादृश प्रतिपादनं कया शक्त्या न अभिधया न गौण्यावृत्त्या न च लक्षणया अहम निर्गुणः अहम असंगः अहम अनिर्देश्यः। तो निगमः कथम बोधयति? तर्हि श्रुतयः कथयन्ति, हे अखिल शक्त्यवबोधक, निगमः अनुचरेत। निगमः यह वर्तते स अनुचरेत, प्रतिपादयेत, बोधयेत। निगमः बोधयति, निगमः अनुचरेत। किं बोधयति निगमः? तर्हि उच्यते ते अनुचरेत, मने त्वां बोधयेत। अत्र कर्मणि षष्ठी वर्तते। निगमः हे अखिल शक्त्यवबोधक, निगमः त्वां अनुचरेत, त्वां प्रतिपादयेत, त्वां बोधयेत। तो कीदृशं त्वां बोधयेत? षष्ठी अत्र कर्मणः शेष विवक्षया षष्ठी विभक्ति वर्तते। अर्थः कि निगमः त्वां अनुचरेत, त्वां प्रतिपादयेत, त्वां बोधयेत। कदा? सदा नहीं। कीदृशं त्वां? तर्हि अनुचरतः, अनु पश्चात चरतः, विचरतः।
सृष्टेः अनन्तरं नाना अवतारान् गृहीत्वा चतुर्भुजादीनि नाना रूपाणि गृहीत्वा यदा भवान् अनुचरति क्रीडति कया सह क्रीडति तो अजया स्वकीयया शक्त्या मायया अनुचरतः मायया क्रीडतः विविधावतारैः विविधसगुणस्वरूपैः क्रीडतः ते अनुचरेत मने त्वां प्रतिपादयेत। सदा नहीं, यदा भवान नित्य बुद्ध मुक्त स्वभावः निर्गुणः निराकारः तदा निगमस्य किं सामर्थ्यं यत् निगमः भवन्तं बोधयेत्। अतः क्वचित् कदाचित् अजया मायया अनुचरतः ते अनुचरेत। हे अखिल शक्ति अवबोधक निगमः श्रुति वेदः क्वचित् कदाचित् अजया मायया अनुचरतः क्रीडतः चिदानंदमयं शरीरं गृह्णतः अर्थात चिदानंदमय शरीरं गृह्णन्तं मायोपाधिकं मायाविशिष्टं ते त्वां निगमः बोधयति। तदानीं त्वं निगमस्य विषयः भवसि। अतः तदानीं वयं भवद्बोधने प्रमाणभूताः भवामः। अतः वयं प्रमाणभूताः त्वमेव समर्थः असि अगजगदोकशाम् अजायाः अविद्यायाः मायायाः अपसारणे। त्वादृशमेव भवन्तं श्रुतयः प्रतिपादयन्ति। शिव महिम्न स्तोत्रेपि प्रतिपादितं भगवतः त्रिविधं स्वरूपम्। एकं स्वरूपम् अतीतः पंथानम् इंद्रियातीतं स्वरूपं निर्गुणं पुनः सगुणं स्वरूपम् एतत् समग्रं ब्रह्मांडं ब्रह्मांडानि तदपि पूर्णरूपेण वक्तुं कस्य सामर्थ्यं भवति। पुनः यदा भवतः चतुर्भुजस्वरूपम् अथवा कैलासे तादृक् त्रिशूलादि गंगादि संपन्नं स्वरूपं तदा तत्स्वरूपं शब्देन गृह्यते। अतः पुष्पदन्तेनापि तत्र प्रतिपादितम् अतीतः पंथानं तव च महिमा वाङ् मनसयोः। पुनः
कतिविधः गुणः कस्य विषयः इति सगुणस्वरूपस्य जगद्रूपस्य वर्णनं कृतम् अन्ते वर्तते पदे त्वर्वाचीने पतति न मनः कस्य न वचः। अर्वाचीनं यत्स्वरूपं कृष्णादिस्वरूपं रामादिस्वरूपं कैलासवासी प्रभृति यत्स्वरूपं विराजते मायया अनुचरन्तं त्वां निगमः प्रतिपादयति। अत्र विविधाः श्रुतयः निर्दिष्टाः सन्ति स्वामिना। यतो वा इमानि भूतानि जायन्ते यो ब्रह्माणं विदधाति पूर्वं यो वै वेदांश्च प्रहिणोति तस्मै तं ह देवम् आत्मबुद्धिप्रकाशं मुमुक्षुर्वै शरणं प्रपद्ये यम् आत्मनि तिष्ठन् सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यादि श्रुतयः माययानुचरतः तव प्रतिपादनं कुर्वन्ति। एवं अस्मिन् श्लोके प्रथमं वाक्यं वर्तते जय जय त्वं जय जय त्वं उत्कर्षम् आविष्कुरु कुरु। अत्र एकं पदं त्यक्तम् अजित्। अहम उत्कर्ष आविष्करणे कथं समर्थः तत्र संबोधनं दत्तं वर्तते यत् भवान् अजितः वर्तते केनापि जितः नास्ति भवान्। अतः हे अजित त्वं जय जय स्वकीयम् उत्कर्षं स्वयं आविष्कुरु। दोषगृभीत गुणाम अगजगदोकसाम अजाम त्वं जहि त्वं अगजगदोकसाम जीवानाम दोषगृभीत गुणाम अजाम जहि यत् तृतीयं वाक्यं वर्तते यत् त्वं आत्मना समवरुद्ध समस्त भगः असि। हे अखिल शक्ति अवबोधक परमात्मन निगमः वेदः क्वचित् कदाचित् अजया मायया अनुचरतः क्रीडतः ते अनुचरेत् त्वद्विषयकं ज्ञानं जनयेत्। एवं अत्र चत्वारि वाक्यानि सन्ति। येषां यः अभिप्रायः श्री स्वामिना प्रतिपादितः स एवात्र अत्र यथामति बोधितः। जय जय जहि अजाम अजित दोष गृभीत गुणाम त्वमसि यदात्मना समवरुद्ध समस्त भगः अगजगदोकसाम अखिल शक्त्यवबोधकते क्वचिदजयात्मना च चरतोऽनुचरेन्निगमः। अद्यैवं
वेदस्तुतेः अध्यायस्य 14। वेदस्तुतेः प्रथमः यः अयं श्लोकः तस्य विषये प्रतिपादितं। पुनः श्वः अस्मिन्नेव समये वेदस्तुतेः द्वितीयः यः श्लोकः तद्विषये वक्ष्यते। ओम शांति शांति शांति।